नमः। आदौ सर्वेषां हार्दं स्वागतम् अभिनन्दनम्। अस्माकं सौभाग्यमस्ति कि अस्माकं मध्ये एतादृशं संस्थानम् अस्ति यः सम्पूर्णदेशे एव न अपि तु विदेशेऽपि ये जनाः निवसन्ति तान् संस्कृतं प्रति प्रेरयति, पाठयति, बोधयति च। वयं सर्वेपि जानीमः एव उत्तरप्रदेश संस्कृत संस्थानेन प्रथम-द्वितीयस्तरयोः ऑनलाइन कक्षा सञ्चाल्यते, यत्र सहस्राधिकाः जनाः लाभान्विताः भवन्ति। अस्माकमपि दायित्वं भवति। किं दायित्वम्? अत्र शुल्कं तु न स्वीक्रियते। अस्माकं दायित्वम् अस्ति कि वयमपि संस्कृतस्य प्रचाराय प्रसाराय स्वस्तरे स्थानीयस्तरे यावत् कर्तुं शक्नुमः तावत् कुर्मः। अतः एव प्रेरणासत्रमपि समायोज्यते संस्थानेन कि वयं कश्चन प्रेरकः आगच्छति यः अस्मान् प्रेरयति कि संस्कृतपठनेन कः लाभः, वयं किं किं कर्तुं शक्नुमः, अस्माकं जीवने प्रभावः कः, एतत् सर्वं मुख्यः विषयः भवति। तस्मिन्नेव क्रमे अद्य वयं सर्वेपि प्रेरणासत्रेऽस्मिन् समागताः स्मः। तो सर्वेषां स्वागतम् अभिनन्दनं। वयं जानीमः अस्माकं ऋषिकालात् परम्परा अस्ति। का परम्परा? सा परम्परा अस्ति वयं कस्यापि कार्यक्रमस्य शुभारम्भं यदा कुर्मः तस्मात् प्राक् मङ्गलाचरणं भवति। अतः अद्य वयं तामेव परम्परां निर्वोढुं सरस्वती वन्दनां गापयितुं अस्माकं मध्ये समुपस्थिता अस्ति संस्कृतसेविका शिक्षार्थी अस्माकं भगिनी वैभवी भगिनी। तां निवेदयामि कृपया कार्यक्रमस्य शुभारम्भं कर्तुं तस्मात् प्राक् सरस्वती वन्दनां करोतु इति निवेदयामि। वैभवी भगिनी ध्वनि श्रूयते? करोतु। या वीणा वरदण्ड मण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शङ्कर प्रभृतिभिः देवैश्च वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्म विचार सार परमा माद्यां जगद्व्यापिनी वीणा पुस्तक धारिणीमभयताम् जाड्यान्धकारापहाम् हस्ते स्फटिक मल्लिकां विदधतीं पद्मासने संस्थिता वन्दे तां परमेश्वरी भगवती बुद्धिं प्रदां शारदां बुद्धिं प्रदां शारदाम्। अस्तु, धन्यवादः। बहुशोभनं। मधुरकण्ठेन गीतवत्यै भगिन्यै धन्यवादः। निश्चयेन सरस्वती मातुः अधुना प्रसन्ना एव।
भवती मधुरेण स्वरेण गीतवती। अस्तु, धन्यवादः। अनन्तरम् अस्मिन्नेव क्रमे संस्थानगीतिकां गापयितुं अथ श्री संस्कृत संस्थान गीतिका। श्रुतिसार भार विचार हारम ग्रायत प्रतिपलमलम निज संस्कृतिं जनमोहनीं संवर्धयत कविकुल्कलम् ऋषिमुनि महापुरुषादिभूषित संस्कृतं जन यत् श्रुतुं संस्थानमेतत् जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादिकविकमनीय रचना सारकं गुणिमन्दिरं भवभूतिपञ्चमवेद भारत भाव भावन च मंदिरम कवि कालिदास कला कलापम दर्शयत कवि संस्कृतम संस्थानमेतत् तत जयतु भुवि उत्तर प्रदेश जमद्भुतम प्राकृत कवित्व विकासकम मृदुपालिकाव्य विभावकम पुरुषार्थ पथ संसर्जकम प्रादेशिकम गुरुदर्शकम भाषा प्रसारण धर्मलीन मालौलिकम बुध भवितम संस्थान में तत जयतु भुवि उत्तर प्रदेश जमद्भुतम योग प्रयोग पुरोहिता दिशुराष्ट्र वैभव रक्षकम निद्राणि मिलित चक्षुषां द्रुतमेव नेत्र विमोचकम साहित्य दर्शन मूल भित्ति नवीन कवि गुण शोधिकम संस्थान में तत जयत भुवि उत्तर प्रदेश जमद्भुवम् भवन्ति। तस्मिन्नेव क्रमे अस्माकं भगिनी प्रयासं कृतवती, अतः भगिन्यै धन्यवादः। संस्थानगीतिका भवति किमर्थं? संस्थानगीतिका भवति राष्ट्राय समाजाय यत् संस्थानम् अहर्निशं प्रचारं प्रसारं कार्यं करोति, संस्कृतस्य प्रचारं करोति, तादृशं संस्थानम् अस्माकं कृते वन्दनीयम्। अतः वयं गीतिका माध्यमेन स्वभावं प्रकटयामः। अस्तु, अग्रे वयं सर्वेपि जानीमः अस्माकं देशे यथा मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव। तो अतिथिदेवो भव, तो अस्माकं मध्ये अपि अतिथयः समागताः सन्ति। वाचिक वाक्पुष्पैः स्वागतगीतं गापयितुम् अहं विदुषी भगिनीं निवेदयामि। कृपया आगत्य स्वागतगीतं गापयतु। नमो नमः सर्वेभ्यः। अहमद्य स्वागतगीतं गायामि। समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमास्व मे। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। प्रणति भावैर्व्यावरामः स्वागतं शुभवन्दनम्। प्रणति भावैर्व्यावरामः स्वागतं शुभवन्दनम्। शब्दपुष्पै राजराम, शब्दपुष्पै राजरामः श्रीमताम् अभिनन्दनम्। प्रणति भावैर्व्यावरामः
व्यावरामः स्वागतं शुभवन्दनम् अतिथिदेवा वयं हृदयं सभाजन्पात्रं विधाय अतिथिदेवा वयं हृदयं सभाजन्पात्रं विधाय प्रीतिकुङ्कुमाक्षतैर्भावै समं तस्मिन् निधाय प्रीतिकुङ्कुमाक्षतैर्भावै समं तस्मिन् निधाय नयनदीपै वयं कुर्मो मतिमतां नीराजनम् नयनदीपै वयं कुर्मो मतिमतां नीराजनम् प्रणतिभावै व्यावरामः स्वागतं शुभवन्दनम् प्रणतिभावैर्व्यावराम स्वागतं शुभवन्दनम् स्वागतं शुभवन्दनम् स्वागतं शुभवन्दनम् धन्यवादः अस्तु भवत्येपि धन्यवादः। अस्तु अग्रे अस्मिन्नेव क्रमे वयं सर्वेपि ज्ञातुमिच्छामः कि अस्माकम् अतिथयः के अस्मान् के उद्बोधयिष्यन्ति के प्रेरयिष्यन्ति। तो अतिथि परिचय पुरस्सरं वाचिक स्वागतं प्रस्ताविकञ्च कथयितुम् अस्माकं ज्येष्ठाः प्रशिक्षकवर्याः समुपस्थिताः सन्ति। महेन्द्र मिश्र महोदयाः, अहं निवेदयामि महोदयं कि कृपया अतिथि परिचय पुरस्सरं वाचिक स्वागतं करोतु इति। नमस्कारः, सुप्रभातं, सुस्वागतम्, अभिवादये। अहमस्मि महेन्द्रः। कार्यक्रमे अस्मिन् सर्वेषां हार्दं स्वागतम्, अभिनन्दनं च। उत्तरप्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन सञ्चालितानां प्रथम द्वितीय स्तरीय संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन प्रेरणासत्राणि प्रचलन्ति। तस्य अंतर्गते आयोजिते कार्यक्रमे अस्मिन् भवतीनां च सर्वेषामपि हार्दं स्वागतम्, अभिनन्दनं च करोम्यहम्। अद्य अस्माकं महत् सौभाग्यं यत् संस्कृतस्य परमविद्वांसः अस्माकं मध्ये समुपस्थिताः सन्ति। अस्माकं मध्ये समुपस्थिताः सन्ति संस्कृतस्य परमविद्वांसः के इंटर कॉलेज इत्यस्य प्रवक्ता श्रीमन्तः डॉक्टर सुधाकर तिवारी वर्यः महोदयः संस्कृत भारत्याः कन्नौज जनपदस्य जिला मंत्री रूपेण अपि कार्यं करोति। संस्कृतस्य विषये महोदयस्य महती श्रद्धा अस्ति। महोदयः MA BEd नेट JRF PhD इत्यादिषु उपलब्धयः प्राप्तवन्तः। महोदयस्य जन्मस्थानं मम जनपदस्य समीपे एव लक्ष्मीपुरम् इति जनपदे नीम ग्रामे अस्ति। तो तावद् अहं महोदयस्य वागपुष्पैः स्वागतं करोमि। संस्थानद्वारा सञ्चालिताः विविधाः योजनाः सन्ति। यतोहि भवन्तः जानन्ति एव संस्थानं न केवलं ऑनलाइन माध्यमेन कक्षाः चालयन्ति अथ च ऑफलाइन माध्यमेन इत्युक्ते गृहे गृहे संस्कृतम् इति योजना अपि चलति। संस्थानेन योग पौरोहित्य इत्यादिषु अपि योजनाः चलन्ति।
यत्र छात्राः निःशुल्कमाध्यमेन पठितुं शक्नुवन्ति। तस्य कृते संस्थानद्वारा प्रमाणपत्रम् अपि लभते। पुनः ये संस्कृतं विषयं चित्वा सिविल सर्विस इत्यस्य कार्यक्रमे सहयोगं कर्तुम् इच्छन्ति, तेषां कृते अपि निःशुल्क कोचिंग व्यवस्था अपि संस्थान द्वारा क्रियते। सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः मान्य निदेशकेभ्यः श्रीमन्तः विनय श्रीवास्तव महोदयेभ्यः अपि अहं हार्दं स्वागतम् अभिनन्दनं करोमि। संस्थानेन सञ्चालितायाः समग्र संभाषण योजनायाः यः परिवेक्षकं करोति अस्माकं योजना प्रभारी महोदयः, योजना सर्वेक्षकाय श्रीमन्तः भगवान सिंह चौहान वर्याय अपि अहं हार्दं स्वागतम् अभिनन्दनं करोमि अस्मिन् कार्यक्रमे। समग्रं प्रशिक्षणं येषां नेतृत्वे चलति, नेतृत्वे भवति, सम्पाद्यते, तादृशः अस्माकं प्रशिक्षण प्रमुखेभ्यः श्रीमन्तः सुधिष्ठकुमार मिश्र महाभागेभ्यः अपि अहम् अत्र हार्दं स्वागतम् अभिनन्दनं करोमि। योजना समन्वयने, कक्षा प्रबन्धने, प्रशिक्षक प्रबन्धने, प्रशिक्षण प्रबन्धने च निरन्तरं निरतेभ्यः प्रशिक्षणं समन्वयकेभ्यः श्रीमन्तं धीरज मैठाणी वर्येभ्यः, श्रीमन्त दिव्यरंजन महोदयेभ्यः, सुश्री भगिनी राधा शर्मा इति एतेभ्यः अपि हार्दं स्वागतम् अभिनन्दनम् अस्मिन् कार्यक्रमे अस्मिन् ये सरस्वती वंदना, मंगलाचरणं, संस्थान गीतिका, सुभाषितं, संवाद कथनं, प्रतिभा प्रदर्शनम् इति एतेषु ये भागग्रहणं कुर्वन्ति तेषाम् अपि अहं स्वागतम् अभिनन्दनं करोमि। अस्माकं कक्षायाः, अस्माकं कार्यक्रमस्य प्राणभूतेभ्यः, शिक्षार्थिभ्यः, अन्य सामाजिकेभ्यः च हार्दं स्वागतम् अभिनन्दनं करोमि। पौनः पुण्येन पुनरेकवारं समेषां स्वागतम् अभिनन्दनं। कार्यक्रमः प्रचलति, आनन्दं स्वीकुर्वन्तु, म्यूट् भूत्वा शृण्वन्तु। यदा प्रस्तुति भवति तदा कैमरा उद्घाट्य स्वकीया प्रस्तुति दातव्या। अस्तु, जयतु संस्कृतं, जयतु भारतं, लसतु संस्कृतं चिरं, गृहे गृहे च पुनरपि। धन्यवादाः। स्वागतेभ्यः महोदयेभ्यः धन्यवादः। अस्माकं शिक्षार्थिनः सन्ति, अत्र सर्वेषां प्रस्तुतिः भवितुं तु न अर्हति, किन्तु केचन जनाः सन्ति तेषां प्रस्तुतिः भविष्यति। वयं पश्यामः ते 10 दिवसेषु अधुना किं किम् अधीतवन्तः, यतोहि 20 दिवसेषु अयं कार्यक्रमः प्रचलति। तर्हि तस्मिन्नेव क्रमे सुभाषितं कथनाय धैर्यशील महोदयं निवेदयामि। धैर्यशील महोदयः अस्ति वा? नमो नमः। श्रूयते वा? आमाम्, आयाति महोदय। सर्वेभ्यो नमः। सुभाषितमस्ति। शैलेन मामिकं लौकिकं न दधेत्, चन्दनं न वने वने तच्चन न जनेत्। धन्यवादः। श्रूयते वा? आमां, हरि ओम्। अस्तु, धन्यवादः महोदय। एते महोदयाः यत्र कारयाननिर्माणं प्रचलति, कारयाननिर्माणं भवति, तत्र कार्यं कुर्वन्ति। सामाजिके ये जनाः यत्र कुत्रापि कार्यं कुर्वन्ति, निवसन्ति, अस्माभिः सह योजिताः भवन्ति चेत् अस्माकं कृते उपकृतः एव। वयं सर्वेपि इच्छामः कि संस्कृतं जनभाषा भवेत्। अस्मिन्नेव क्रमे अग्रे अहम् अनुभवकथनाय, कक्षागतम् अनुभवकथनाय शशाङ्क शुभाङ्ग महोदयं निवेदयामि। कृपया कक्षागतम् अनुभवं कथयन्तु।
नमो नमः महोदय, सर्वेभ्यो नमो नमः। गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः, गुरु साक्षात् ब्रह्म तस्मै श्री गुरुवे नमः। मम नाम शशांकः शुभंगा। अद्य अहं स्वस्य संस्कृत अध्ययनस्य अनुभवं भवन्तः समक्षं कथयामि। मम संस्कृत अध्ययनस्य प्रेरणा एकदा विद्यालये संस्कृत कक्षायाम् आरब्धा। अध्यापिकायाः मधुरं वाचनं, भाषायाः मधुरता च मम हृदयं स्पृशताम्। संस्कृत न केवलं भाषा अपितु संस्कृतिः अपि अस्ति इत्यहं तदा ज्ञातवान्। अहं यदा संस्कृत ग्रन्थान् पठामि तदा मम चिन्तन शक्तिः विकसिता भवति, विचाराः च स्पष्टाः भवन्ति। रामायणं महाभारतं भगवद्गीता च पठित्वा अहम् आत्मिकं स्मृति अपि अनुभूतवान्। मम मित्राणि सहपाठिनः च यदा मां संस्कृतं भाषमानं पश्यन्ति तदा ते अपि उत्साहिताः भवन्ति। अहं तान् प्रेरयामि। भाषा न केवलम् अध्ययनस्य विषयः अपितु आत्मविकासस्य साधनम् इति। मम पत्नी अपि संस्कृत अध्ययने मम प्रेरणया प्रवृत्ता। आवां सह संस्कृतं पठावः, चर्चा कुर्मः च। वर्तमान काले अपि अहं सामाजिक माध्यमेषु संस्कृतस्य प्रचारं करोमि। लघु श्लोकान् सुवचनानि च यदा पठामि जनाः आनन्देन पठन्ति, चिन्तयन्ति च। संस्कृत भाषा अमूल्या रत्नमेव अस्ति। तस्य अध्ययनं न केवलं ज्ञानाय अपितु आत्मगौरवाय अपि। एवं संस्कृत पथे मम यात्रा निरन्तरं स्फूर्तिदायिनी अस्ति। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। महोदयेभ्यः धन्यवादः। अग्रे समयः अधिकः नास्ति, तदर्थं साक्षात् नाट्यप्रस्तुतिं कर्तुं प्रिया भगिनी, मीना भगिनी, अर्चना भगिनी, विदुषी भगिनी च आगच्छेयुः। नमो नमः सर्वेभ्यः। अद्यतन अस्माकं प्रस्तुतेः त्रयः उद्देश्याः सन्ति। प्रथम उद्देश्यः एतत् प्रदर्शयितुं यत् अस्माकं स्वपरिचयः सुचारुरूपेण ज्ञायते। द्वितीय उद्देश्यः किञ्चित् विशिष्टं विनोदं कर्तुं। तृतीय उद्देश्यः तु उत्तरप्रदेशस्य पर्यटनस्थलानाम् अथवा विशिष्टवस्तूनां प्रचारः कर्तुं। धन्यवादः। चिंता नास्तु, चिंता नास्तु, चिंता नास्तु, चिंता नास्तु। मीना भगिनी म्यूट अभवत्। मीना भगिनी म्यूट अभवत्। कोलाहलं मास्तु, सर्वाः स्वयं परिचयं ददातु। अधुना सम्यक् वा? आम् आम्। नमो नमः सर्वेभ्यः। अधुना अहं स्वस्य परिचयं दास्यामि। मम नाम विदुषी। अहम् एका आहार विशेषज्ञा, हास्य कणिका विशेषज्ञा च अस्मि। अहं तत्र निवसामि यत्रस्य छुरिका बहु प्रसिद्धाः सन्ति। चिन्तयतु चिन्तयतु, अहं कुत्र निवसामि? काश्मीरे निवसति किम्?
न अहं काश्मीरे न निवसामि। रामपुरी रामपुरे निवसति भगिनी। आम् सम्यक्, अहं रामपुरे निवसामि। बहु सम्यक् भगिनी, बहु सम्यक्। नमो नमः सर्वेभ्यः। अधुना अहं स्वस्य परिचयः दास्यामि। मम नाम प्रिया श्रीवास्तवः। अहम् एका गृहिणी अस्मि। अहं तत्र निवसामि यत्र स्थानं भगवान् श्रीरामस्य प्रबलः शत्रुः रावणस्य जन्मस्थानमपि आसीत्। चिन्तयतु अहं कुत्र निवसामि। भगिनी भवती लङ्कायां वसति किम्? न नोएडा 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 आं भगिनी, बहु शोभनम्। नोएडा मम मातुः गृहमपि तत्र अस्ति। आम् आं भगिनी, बहु शोभनम्। अहं नोएडायां निवसामि। नमो नमः सर्वेभ्यः। मम नाम मीनाशा। अहम् एका स्वयंसेविका अस्मि। अहं तत्र निवसामि यत्र सप्तमातृरूपे भगवान् शिवः विराजमानः अस्ति। चिन्तयतु अहं कुत्र निवसामि। काश्यां वा? भुजतु अहम् इतोपि एक उदाहरणं दास्यामि। बरेली नगरां निवसति भगिनी। सत्यं सम्यक् एव उक्तम्। अहं बरेलीनगरे एव निवसामि। नमो नमः नमो नमः सर्वेभ्यः। मम नाम अर्चना दुबे। अहम् एका माता अस्मि। अहं तत्र निवसामि यत्र नैमिषारण्यधामः अस्ति। तत्र नैमिषारण्यधामः अस्ति। चिन्तयतु अहं कुत्र निवसामि। सीतापुरे निवसति भगिनी। आम्, बहु सम्यक्, शोभनम्। अहं सीतापुरे निवसामि भगिनी। सविता दीदी म्यूट अस्ति। अस्माकं संस्थानस्य एकः प्रशिक्षकः अस्ति। नाम अस्ति महेन्द्र महोदयः। सः अपि सीतापुरस्थः एव। भवती तं विस्मृतवती किम्? न भगिनी, अहं न विस्मृतवती। सम्यक्, बहु सम्यक्, बहु सम्यक् भगिनी। इतोपि एकः प्रश्नः अस्ति। मम भगिनी पूनम सिंहः तत्र निवसति यत्रस्य अमृति शीतलाधाम मन्दिरम् इत्र च बहु प्रसिद्धः अस्ति। चिन्तयतु कुत्र निवसति मम भगिनी। सम्भवतः गुरुग्रामे। तत्र अपि शीतला मातुः मन्दिरं बहु प्रसिद्धः अस्ति। एकः शक्तिपीठः अपि अस्ति। अमृति इत्युक्ते? अमृति इत्युक्ते इमर्ति भगिनी। परञ्च भवत्याः उत्तरं सम्यक् नास्ति। एकम् इतोपि उदाहरणं दास्यामि। भगिन्याः स्थाने 2019 तमे वर्षे नदिया के पार चलचित्रस्य शूटिंग अपि अभवत्। उत्तर प्रदेशस्य नगरं यः शिराजे हिंद नाम्ना अपि प्रसिद्धः आसीत्। चिन्तयतु चिन्तयतु, नदिया के पार मम भगिनी कुत्र निवसति? जौनपुर। भगिनी जौनपुरे निवसति। सम्यक् भगिनी, सम्यक् सम्यक्। वयं सर्वे भिन्नाः भिन्नाः नगरतः आगच्छामः, परञ्च ध्येयः केवलः एकः। संस्कृतं पठनीयं, संस्कृतेन वार्तालापं करणीयं, संस्कृतस्य प्रसारणमपि करणीयं। सर्वे वदन्तु संस्कृतं, जयतु संस्कृतं, जयतु भारतं, पठतु संस्कृतं, प्रसारयतु संस्कृतं। जय हिंद, जय भारत। धन्यवादः सर्वेभ्यः। अस्तु, धन्यवादः। प्रहेलिका माध्यमेन वयं सर्वेपि ज्ञातवन्तः स्थानविषये। तदनन्तरं वयं यस्य समयस्य प्रतीक्षां कुर्वन्
स्मः सः समयः समागतः, अतः अहम् अधिकं समयं न स्वीकृत्य साक्षात् प्रेरकमहोदयं श्रीमन्तं सुधाकर महोदयं निवेदयामि, आकारयामि च। कृपया आगत्य अस्मान् प्रेरयन्तु, उद्बोधयन्तु। वयं कथं संस्कृतक्षेत्रे समाजे कार्यं कर्तुं शक्नुमः, संस्कृतपठनेन को लाभः, एतादृशं विषयम् आधृत्य अस्मान् उद्बोधयन्तु, निवेदयामि। हरि ओम्। हरि ओम्। हरि ओम्। ध्वनिः श्रूयते वा? आमाम्, आयाति महोदय, धन्यवादः। सर्वेभ्यः नमो नमः। संस्कृतसम्भाषकेभ्यः, ये अत्र शिक्षकाः तथा च छात्राः सन्ति, सर्वे ज्येष्ठाः श्रेष्ठाः तथा च धन्यवादारः, ये देववाणीं पठित्वा 10 दिवसेषु एव एतादृश सम्यक्रूपेण उच्चारणं तथा च सम्भाषणं कुर्वन्तः सन्ति। एतेषां कृते अपि अहं धन्यवादं ज्ञापयामि। यतोहि संस्कृतभाषा सर्वेषां जनानां मनसि अस्ति यत् संस्कृतं कठिनं, किन्तु अत्र संस्कृतसम्भाषणं पठित्वा संस्कृतं सरलम् इति अनुभूयते इति मे विश्वासः। सर्वप्रथमं तु अहं मङ्गलाचरणं वदामि, तदनन्तरं स्वस्य विषयान् स्थापयामि। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च करतारौ वन्दे वाणी विनायकौ। भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ, याभ्यां विना न पश्यन्ति सिद्धाः स्वान्तास्थमीश्वरम्। वन्दे बोधमयं नित्यं गुरुं शङ्कररूपिणं, यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते। सम्प्रति एकः एव प्रश्नः समुपद्यते सर्वेषां, यत् संस्कृतस्य उद्देश्यं किम्, संस्कृतं पठित्वा को लाभः। हिंदी भाषायाः वदामः चेत् आज के आधुनिक युग में एक ही प्रश्न उठता है कि अर्थोपार्जन जगत का सबसे महत्वपूर्ण विषय है। इस अर्थोपार्जन में हम संस्कृत क्यों पढ़ें? तो एतदर्थम अहं संस्कृतेन वदामि यत् संस्कृतं किमर्थं, संस्कृत संभाषणं किमर्थम्। उत्तरम् अस्ति, एतस्य शिबिरस्य परम उद्देश्यं संस्कृतं प्रति रुचिः, संस्कृतं नाम संस्कृत साहित्यस्य प्रति प्रीतिः तथा च संस्कृतिं प्रति प्रीति रुचिः जागरणं च। संस्कृत साहित्य नाम आयुर्वेदं, योग विज्ञानम्, अर्थशास्त्रं, प्राचीन शल्य चिकित्सा शास्त्रं तथा च नागरिक जीवनस्य व्यवहारे ये आवश्यकाः बिन्दवः सन्ति तेषां कृते रामायणं महाभारतं च पठितुम् एतत् संस्कृतम् आवश्यकम्, येन अस्माकं ज्ञानं विज्ञानं वर्धितुं भवति। अधुना सम्प्रति पश्यन्तु सर्वे, योगशास्त्रे यत् महर्षि पतञ्जलेः योगसूत्रम् इति अष्टाङ्गयोग, यम नियम आसन प्राणाहार प्रत्याहार धारणा ध्यान समाधि इति एते अष्टांग योगस्य 8 साधनानि सन्ति। तो एतेषां कृते यदि वयं पठितुं इच्छामः चेत् कथं? संस्कृतं विना तो पठितुं सम्भवं न भवति। तो एतदर्थं संस्कृतम् आवश्यकम्। तथा च अहं स्वस्य अनुभवं वदामि चेत् संस्कृतं पठित्वा तथा च संस्कृतभाषां ज्ञात्वा
अद्य जनाः अत्याधुनिकाः सन्ति नात्र अस्ति सन्देहः। अत्र सन्देहः नास्ति यत् भवन्तः यदि संस्कृतं पठित्वा भाषणं कुर्वन्ति, वार्तालापं कुर्वन्ति, संस्कृतं लिखन्ति, तदा भवन्तः अत्याधुनिकाः सन्ति। यतोहि आङ्ग्लं तु सर्वे वदन्ति एव अस्मिन् समये। वर्तमाने सर्वे आङ्ग्ल भाषयितारः सन्ति, किन्तु संस्कृतं यदि मुखे अस्ति तदा सम्माननमपि भवति, तथा च ज्ञानमपि भवन्तः तेषाम् अग्रे एक कदम भवन्ति, एक पदम। सम्प्रति व्यापार इति अर्थोपार्जन एतस्य कृते किम् आवश्यकं, संस्कृतं कथं भूमिकां निर्वहयति इति यदि वदामि चेत् संस्कृतं पठित्वा भवन्तः संस्कृतवार्तालापे तथा आकाशवाण्यां भविष्यन्ति, एकं पदं। द्वितीयं व्यक्तिगत संस्था तथा च संस्थागत संस्था। व्यक्तिगत इत्युक्ते प्राइवेट, संस्थागत इत्युक्ते सर्वकारीय व्यवस्थायां। तो व्यक्तिगत विद्यालयेषु यथा जयपुरिया, एलपीएस, जेपीएस, केपीएस बहूनि व्यक्तिगत संस्थागतानि विद्यालयाः सन्ति, बहवः विद्यालयाः सन्ति। तेषु भवन्तः चिताः भविष्यन्ति, इत्युक्ते चयनिताः भविष्यन्ति। तेन माध्यमेन अपि रोजगाराः प्राप्यते। तथा च संस्कृतमाध्यमेन यथा संस्थागत विषयेषु पश्यामः चेत् टीजीटी, पीजीटी इत्युक्ते टीजीटी इत्युक्ते प्रशिक्षित स्नातक शिक्षकाः, तथा पीजीटी परास्नातक प्रशिक्षित शिक्षकाः, पोस्ट ग्रेजुएट टीचर इति नाम्नाः पदानि सन्ति। तेषु अपि भवन्तः चिताः भविष्यन्ति यदि संस्कृतं पठन्ति वदन्ति च। इतोपि अग्रे यदि उच्चशिक्षायां गन्तुम् इच्छन्ति चेत् यथा विद्यावारिधि इत्युक्ते पीएचडी, नेट जेआरएफ इत्युक्ते इति कृत्वा भवन्तः आचार्याः, सहायक आचार्याः, वरिष्ठ सहायक आचार्याः अपि भविष्यन्ति इति। अग्रे आगच्छति योगशास्त्रम्। यदि भवन्तः अष्टाङ्गयोगं पठित्वा यथा रामदेव सम्प्रति करोति तद्वत् एव यदि कर्तुम् इच्छन्ति, तदा संस्कृतं ज्ञात्वा पठित्वा च अग्रे भवन्तः अर्थोपार्जनं तथा च सम्माननम् अपि प्राप्स्यन्ति, नास्ति अत्र सन्देहः। इतोपि एकः प्रश्नः आगच्छति, संस्कृतभाषायाः यदि तुलनां जनाः कुर्वन्ति तो तेषां सदृशः मूढाः न सन्ति जनाः। यतोहि संस्कृतस्य तुलना कथं, यथा अस्माकं गृहे माता यदि अस्ति सा वृद्धा जाता तो तस्य पलायनं कारयामः वा? न। मातुः स्वास्थ्यं, मातुः संरक्षणं, मातुः उन्नतिः अस्माकं दायित्वं भवति। यथा अहं यदि लघु आसं बाल्यकाले तथा माता मम संरक्षणं कृतवती, अस्माकम् इदानीं दायित्वं मातुः संरक्षणं। संस्कृत मातुः सेवा इत्युक्ते स्वस्य मातुः सेवा। यथा संस्कृते एव संस्काराः सन्ति, संस्कृते एव वसुधैव कुटुम्बकम् इति भावना अस्ति। सम्प्रति अहं शृण्वन् आसम्, एकः सूक्ति वदति, सुभाषित इति वदन् आसीत् छात्राः किम् अत्र सर्वे वरिष्ठाः एव, अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। एषा भावना केवलं संस्कृते एव, न तु आंग्ल, उर्दू इत्यादयः याः भाषाः सन्ति तासां प्राप्यते। केवलं संस्कृते एव एतादृशी भावना प्राप्यते। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। एतादृशी भावना संस्कृते एव अस्ति, न अन्यत्र। इतोपि संस्कृते किं किम् अस्ति, यदि भवन्तः इच्छन्ति चेत् आधुनिकी भाषा कथं संस्कृतम्। अद्य पास्वर्ड इत्युक्ते कूट
कूट शब्दानां रचना, संरक्षित कूट वदन्ति तत् कूट भाषा, कूट शब्दानां निर्माणं संस्कृते एव अति सुरक्षितम् अति सबलं भवति। संस्कृत शब्दानां तो यदि भवन्तः संस्कृतं पठन्ति तथा जानन्ति तदा कूट शब्दानां निर्माणम् अपि करिष्यन्ति। तो कूट शब्देषु कथं कथं करणीयम् एतेन व्याजेन अपि भवतां अर्थप्राप्तिः भवति। यतोहि जीवनस्य परमावश्यकी व्यवस्था यदा अस्ति तद् अर्थव्यवस्था। चत्वारि सोपानानि सन्ति जीवनस्य, धर्म अर्थ काम मोक्ष। तो धर्म इत्युक्ते अस्माकं धर्मः इति संस्कृतपठनं। तथा च भवन्तः आङ्ग्लमपि पठन्तु, हिन्दीमपि पठन्तु, उर्दूमपि पठन्तु, किन्तु संस्कृतम् अनिवार्यं। यदि संस्कृतं न पठन्ति तदा बालानां मनसि न आगमिष्यति अतिथिदेवो भव। सम्प्रति तु हास्टेल् मध्ये अस्माकं बालकाः पठन्ति, ते न जानन्ति कथं भवति मातृश्वसा, कथं मातृश्वशुः तथा च पितृश्वसा, मातामहः मातामही, पितामहः पितामही इति न जानन्ति बालकाः। यतोहि हास्टेल् मध्ये कथं तेषां रक्तसम्बन्धः दृढवतः बलवतः च भविष्यति। स्वस्य अनुभवं वदामि। मम मातृश्वसा अत्र निवसति लखनऊ नगरे, बालागंज स्थानं वर्तते तत्र। तो अहं होलिकोत्सवे तत्र अगच्छम्। तो मम यः भ्राता अस्ति अनुजः, सः अपरस्मिन् गृहे अहं तेन सह अगच्छम्। तदा एकः जनः पृच्छति एषः कः? तो सः वदति मम पितुः साधु भवति, तस्य पुत्रः, इत्युक्ते न जानाति मातृश्वसायाः पुत्रः या मातृश्वशुः पुत्रः एषः। मौसी का बेटा ये नहीं कह सकता, वो कहता है हमारे पापा के साधु के बेटे हैं। तो ये भावना कैसे आईसीएसई बोर्ड से पढ़ रहे हैं। तो एतादृशी भावना कथम आगमिष्यति? संस्कृतं पठित्वा एव। तो सम्प्रति या अनुजा अस्ति सा संस्कृत माध्यमेन द्वादश कक्षायां पठति, सा बहु सम्यक् रूपेण सम्प्रति पठति। अहं 5 वर्षेभ्यः प्राक् एता घटना अहं श्रावितवान् अस्मि। सा 5 वर्षाणि पुरातनी घटना वर्तते। तो सम्प्रति यथा एषा मीना भगिनी मम तो अग्रजा एव, यथा विदुषी एते सर्वे मत्तः ज्येष्ठाः सन्ति। अहं तु एतदेव वदामि, स्वस्य मनसि निधाय अग्रे अस्माकं दायित्वम् अहं संस्कृतं पठामि, तथा च मम बालाः, मम सम्बन्धिनाः, मम ये सम्पर्के सन्ति जनाः, ते अपि संस्कृतेन पठेयुः, संस्कृतेन वदेयुः, येन अग्रे संस्काराणां संस्कृतेः विकासः भविष्यति। यतोहि मनुस्मृतौ मनुनः लिखितम्, एतद्देशप्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्याः सर्वमानवाः। आचार्य मनुनः कथितं मनुस्मृतौ, अस्माकं ये अग्रजन्मनः आसन्, पूर्वजाः आसन्, तेषां पार्श्वे वैदेशिकाः, पृथिव्याः सर्वे मानवाः अत्र भारते आगत्य स्वस्य चरित्रस्य शिक्षितुम् उच्चीकरणं कर्तुम् अत्र आगत्य पठन्ताः सन्ति स्म। सम्प्रति किम् अस्ति? अहम् ऑक्सफोर्ड गच्छामि, लंदन गच्छामि, इंग्लैंड गच्छामि, अत्र गच्छामि, तत्र गच्छामि, पठामि, किन्तु अस्माकं न जानन्ति ते कि अस्माकं या परंपरा सा विश्वगुरु परंपरा। यावत् पर्यन्तं द्वितीयः देशः, द्वितीयं राष्ट्रं विश्वगुरोः पदवीं न प्राप्नोति तावत् पर्यन्तम् अस्माकमेव देशः अस्ति विश्वगुरु। कथं विश्वगुरु अहं न स्मः, वयं न स्मः। अद्यापि अस्माकं देशः विश्वगुरुः अस्ति, किन्तु कारणं किं? येन माध्यमेन विश्वगुरुः अस्ति तद् माध्यममेव संस्कृतम् आसीत्। तस्य माध्यमस्य ह्रासः जातः। कथं जातः? के ये ह्रासं कुर्वन्तः? वयम्, अन्यः न।
वयं केवलम् अहं शिक्षकः अस्मि, किं मम चिन्तनं नास्ति येन माध्यमेन मम जीविका चलति तेन माध्यमेनैव मम बालकस्य अपि अध्ययनं भवेत्। अत्र मम परिचिताः सन्ति, प्रोफेसर्, एसोसिएट् प्रोफेसर्, कुलपतयः सन्ति, किन्तु तेषां बालकाः बीटेक्, एमटेक्, IIT जम्मू, IIT रुड़की, IIT मुम्बईतः कुर्वन्ति। कथं? तेषां जीविका तु 3 लक्ष रूप्यकाणि प्राप्यते प्रतिमाह। 1 लक्ष यावत् मम अस्ति, किन्तु मम किं तस्य मनसि आगच्छति किम् अहं पाठयामि संस्कृतं या मम बालाः पठिष्यन्ति न वा? मम मनसि स्यात् यद् मम बालाः अपि संस्कृतं सः पठेत् एव, तस्य वृत्तिः तथा च तस्य जीविकायाः माध्यमं किमपि भवतु, किन्तु संस्कृतं तस्य कृते आवश्यकं, यतोहि तस्य पालनं पोषणं संस्कृतद्वारा एव अभवत्। तो एतदर्थं संस्कृतम् अत्यावश्यकं। तथा च एकं वदामि, आङ्ग्लभाषायाः केवलम् उद्देश्यं व्यापारः, विश्वव्यापार तस्य विश्व अस्ति यत् तद् विश्वेस्मिन् व्यापारस्य माध्यमं आङ्ग्लभाषायाः अस्ति। केवलम् आङ्ग्लभाषाद्वारा एव तस्य लक्ष्यं भवति विश्व न परिवारः, न तु केवलं माध्यम व्यापारस्य। संस्कृते निगदितं यत् तत्र अतिथि देवो भव, मातृदेवो भव, पितृदेवो भव। अन्यत्र कुत्रापि अन्यस्मिन् देशेषु अहं पश्यामि तत्र एतादृशी विचारधारा न वर्तते। यदि एतादृशी विचारधारा स्यात् तर्हि एते ये आतंकवादयः अथवा ये विच्छृङ्खल विचारधारायाः देशाः सन्ति ते देशाः एतादृशाः न स्युः। तो केवलं मम तु एतदेव अस्ति यत् संस्कृतं पठन्तु। एकमेव सरल संस्कृत सम्भाषणस्य उद्देश्यं मम विचारधारया यत् संस्कृतं यदि वदन्ति तद् अवगच्छन्ति, तद् अनन्तरं तेषां रुचिः जागरणं भवति। कुत्र? लौकिकसाहित्येषु, वैदिकसाहित्येषु, तद् अनन्तरं ये शास्त्र परम्परा अस्ति तत्र, तदनन्तरं तत्र लिखितं महाभाष्ये एकः शब्दः सम्यक् ज्ञातः, एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुक् भवति। यदि एकः शब्दः सम्यक् रूपेण ज्ञातः इत्युक्ते कामधुक् रूपेण किं किं न ददाति। यथा भवन्तः ज्योतिषशास्त्रं पठन्तु, अग्रे किं भविष्यति इति ज्ञानं भवति। कथं ज्ञानं भविष्यति यदि संस्कृतं न जानन्ति? सम्प्रति वञ्चकाः, लुण्ठकाः स्वस्य प्रसार्य एतादृशं प्रचारं कुर्वन्तः सन्ति यत् अस्माकं कोमलचित्तदयालुनः जनाः ये सन्ति ते तत्र गत्वा वञ्चिताः भवन्ति वञ्चकेभ्यः। तो तस्य कारणं किं? स्वस्य अध्ययनं न स्यात्, संस्कृते तस्य ज्ञानं न स्यात्। एकं मन्त्रं न जानन्ति शुद्ध, ते कारयन्ति पौरोहित्यकर्म, ओम अपवित्रा पवित्रो वा सर्वावस्थांगतो हुआ, पूर्णं मन्त्रं न जानन्ति। कः कारयिष्यति? एषा परम्परा कः चालिष्यति यदि संस्कृतं न पठिष्यन्ति सर्वे? अत्रापि रोजगारः अस्ति, किन्तु सुदृढीकरणं, सम्यक् रूपेण अध्ययनं तदैव। यथा एषा भगिनी वदन्ती आसीत् यत् स्थानरूपेण प्रहेलिका माध्यमेन जिलायाः जनपदस्य च अन्वेषणं कथं। यथा अहं छोटी काशीता अस्मि, छोटी काशी इति नाम्नः गोलागोकर्णनाथ क्षेत्र, लखीमपुर खीरी। तो अनेन ज्ञानं वर्धितं भवति, तथा च जनेभ्यः मनसि आगच्छति आम् महोदयः तत्रत्यः अस्ति। तो मित्राणि पठन्तु, तथा च अनेन यत् अवसरः दत्तः संस्थानेन तस्य अवसरस्य बहु समीचीनतया
प्रचार प्रसारं कुर्वन्तु, पञ्जीकरणं कुर्वन्तु अत्र, तथा च सूक्तिमाध्यमेन सुभाषितमाध्यमेन अग्रे अग्रे अवसराः भवन्तु, न भविष्यन्ति तदा अहं वदामि यथा स्वस्य परिवारस्य ह्रासः भवति तद्वत् एव एकस्मिन् दिने एतद् यद् राष्ट्रम् अस्ति सोऽपि मम तदपि मम परिवारः। तो राष्ट्रस्य हानिः इत्युक्ते स्वस्य परिवारस्य हानिः। एकं गीतम् अस्ति बहु समीचीनं वर्तते तत्र संस्कृते। मम गुरूणां ये गुरवः सन्ति तैः लिखितं यस्य रागादिना नो मनो दूषितं तेन काशी अयोध्या गता वा न वा येन माता पिता सेवया पूजितौ मंदिरे तेन पूजा कृता वा न वा मंदिरे तेन पूजा कृता वा न वा दीनहीना अनाथा असक्ता जनाः ये पिपासा क्षुधा व्याधिभिः पीडिता दीनहीना अनाथा अशक्ता जनाः ये पिपासा क्षुधा व्याधिभिः पीडिता अन्नपान औषधि तर्पिता ते यदि यज्ञदानादयो नोष्ठिता वा न वा यज्ञदानादयो नोष्ठिता वा न वा। संस्कृतं वदति केवलं जनाः वदन्ति अद्य अस्माकं वर्तमानसमये एतादृशी विचारधारा प्रचलिता यत् संस्कृते केवलं पूजापाठ इत्यादिकं दान यज्ञ इत्यादिकम् अस्ति। न लिखितम् अस्ति अस्मिन् गीते यदि भवन्तः ये जनाः पिपासिताः तेषां कृते जलस्य व्यवस्थां कुर्वन्ति तर्हि यज्ञं मा कुर्वन्तु। ये दीनहीनाः सन्ति बुभुक्षिताः सन्ति तेषां कृते यदि भोजन व्यवस्थां भवन्तः कुर्वन्ति तथा च ये व्याधियुक्ताः भवन्ति रुग्णाः भवन्ति तेषां कृते औषधि व्यवस्थां यदा कुर्वन्ति भवन्तः तदा दान यज्ञ अनुष्ठान इत्यादिकं मा कुर्वन्तु, नास्ति चिन्ता। भवताम् एतत् जातं यथा एकेन सुन्दरलाल महोदयेन कथितं यदि अहं प्रकृति संरक्षणं करोमि प्रकृतेः संरक्षणं करोमि तदा भगवता रुष्टा भविष्यति यद् अहं धूपबत्ती न जालयामि। यदि धूपबत्ती जालनेन एव भगवतः सन्तुष्टिः अस्ति तर्हि अहं न जालयामि। प्रकृतेः संरक्षणं भगवतः पूजा अर्चना नास्ति वा? तो तद्वत् एव भवन्तः आचरणानि ये सन्ति संस्काराः ये सन्ति तान् उच्चीकरणं संस्कृतं। कुत्रापि लिखितमस्ति यत् अपरस्य जनस्य भगिनीं स्वस्य भगिनीं मा अवगच्छतु। संस्कृत एतद् वदति यत् मम मित्रस्य या भगिनी ममापि भगिनी, मम मित्रस्य या माता ममापि माता, माता भूमि पुत्रो अहं पृथिव्याः अथर्ववेदे कथितमस्ति। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी ऐसा भावना कहाँ आनयति? तो एतादृशी या भावना सा संस्कृत द्वारा एव प्राप्स्यते। अन्यासां भाषायाम् एतादृशी विचारधारा न वर्तते। तो तस्मात् संस्कृतम् आवश्यकम्। संस्कृतेन यद् वदामि चेत् एकं वाक्यम् अस्ति केवलं भारतस्य प्रतिष्ठे द्वये, भारत की दो ही प्रतिष्ठाएं संस्कृतं संस्कृतिस्तथा, केवलं संस्कृतं तथा च संस्कृति अस्माकम्। अस्माकं संस्कृति तदेव बलवती भवति यदा अस्माकं संस्कृतम् अस्ति। यदि संस्कृतं नास्ति तदा अहं कथं ज्ञास्यामः यत् पुराकाले प्राचीनकाले अस्माकम् एतादृशी संस्कृतिः आसीत्। अस्माकं पुराणेषु शास्त्रेषु स्मृतयः या सन्ति तासु लिखितम् अस्ति कि कथं कथं अस्माकं पूर्वजाः आसन् यत् ते उक्तवन्तः यथा जुगसहस्र योजन पर भानु लीले हुताहि मधुरफल जानु। तस्य पार्श्वे किमपि यन्त्रम् आसीत् वा? न सः केवलं पठित्वा प्राचीनकाले यद् यानि शास्त्राणि आसन् तानि पठित्वा लिखितवान् अस्ति।
अदि रिसर्च् भवन्तः कुर्वन्ति तदा सा गणना यत् तस्मिन् लिखितं श्रीमद् रामचरितमानसे तत् सटीक् भवति। तो एतदर्थं मित्राणि संस्कृतम् अत्यावश्यकम्। तो भवन्तः 10 दिवसे शिक्षणम् अवाप्य बहु समीचीनतया उक्तवन्तः। भवतां शिक्षकाः धन्यवादार्ह। यथा अत्र भवतां शिक्षिका अस्ति सविता दीदी, मत्ता ज्येष्ठा। अहमपि संस्कृतसंस्थाने शिक्षकः आसम् 2018-2020 वर्षे अहम् आसम् संस्कृतसंस्थाने। सा मम भगिनी, अहं ताम् अग्रजां वदामि दीदी इति उच्चारामि। तथा च मत्तः अनुजः योगेश अवस्थी महोदयः, तथा च महेन्द्र मिश्रः तत्र वर्तते। सत्यमः अपि अहं सत्यमम् अधिकं न जानामि, किन्तु सः बहु उत्तमः शिक्षकः। अहं शृण्वन् आसम्, तस्य व्याकरण इत्यादिकं सर्वं बहु समीचीनं वर्तते। तो भवन्तः अपि सम्यक् रूपेण अध्ययनं कुर्वन्तु। अत्र पाठित्वा अग्रे अपि सर्वकारीयतन्त्रेषु भवन्तु। यत्र एते बालाः सन्ति ते अपि भवन्तः सम्यक् रूपेण अध्ययनं कुर्वन्तु। यतोहि मम वाक्यम् अस्ति, अध्ययनं हि तपः। अध्ययनमपि तपः अस्ति। यदि अध्ययने तपः भवन्ति तो निश्चयेन भवतां ज्ञानं वर्धयिष्यते, तथा च भवताम् अर्थोपार्जनम् अपि वर्धयिष्यते। किं किं न साधयति कल्पलतेव विद्या। भगवतः श्रीकृष्णेन कथितं, नहीं पवित्रेण, नहीं पवित्र सदृशम विद्या। विद्या की सदृश्य कुछ भी पवित्र नहीं है। तो एतदर्थं भवन्तः सम्यक् रूपेण पठन्तु। एका पंक्ति तस्य गीतस्य पूरयामि यदस्ति, येन दीनहीना अनाथा असता जना, ये पिपासा क्षुधा व्याधिभिः पीडिता, अवन्नपानौषधीतर्पिता ते यदि, यज्ञदानादयो नोष्ठिता वा न वा, यज्ञदानादयो नोष्ठिता वा न वा। भूतले केवलं नाम एकं मनो, भूतले इत्युक्ते पृथ्वी पर, भूतले केवलं नाम एकं मनो, मानवानां महावैरिदूरनिग्रहं, येन वीरेण एतत् मनो निर्जितं, वैरिणस्तेनान्योजिता वा न वा, वैरिणस्तेनान्योजिता वा न वा। अग्रे अस्ति, यस्य मनसि तु अस्ति दया भावना। सर्वेषां मनसि दया भावना न भवति। पश्यन्तु, तत्र पाक मध्ये पश्यतु, अमेरिका मध्ये पश्यतु, चीन मध्ये, किन्तु अस्माकं राष्ट्रे, अस्माकं देशे, भारतदेशे अस्ति। तस्मात् आर्यावर्त इति नाम अस्ति। यस्य मनसि तु अस्ति दया भावना, लोक कल्याणकारी मनोकामना, कल्मषं निखिलं निर्गतं ते यदि, कल्मषं निखिलं निर्गतं ते यदि, तेन सन्न्यासी वृत्तिं कृता वा न वा, तेन सन्न्यासी वृत्तिं कृता वा न वा। तो एतदर्थं वदामि, ये मत्ताः कनिष्ठाः सन्ति अनुजाः, तथा च भगिन्याः सन्ति ये या अनुजा, तान् वदामि, ताः वदामि, यत् वस्त्राणि बहु समीचीनानि भवन्ति, बहु एडवान्स् आधुनिकाः, किन्तु विचारधारा अस्माकं समीचीना पुरातनी एव अस्ति, उन्नता। तो विचारधारा मनसि समीचीना अस्तु, तथा च वस्त्राणां कथमपि धारणं भवेत्। वस्त्रेभ्यः विचाराः न परिवर्तिताः सन्ति, विचारधारा आगच्छति अस्माकं संस्कृतद्वारा। यदि संस्कृतं पठनं भवति तदा विचारधारा उन्नता भविष्यति, बलवती भविष्यति। तो सम्प्रति मम कृते अवसरः प्रदत्तः भवद्भिः, एतदर्थं धन्यवादाः। तथा च
अस्माकम् उत्तरप्रदेश संस्कृतस्थानं यत् अस्ति संस्कृतसंस्थानं तदपि बहु पवित्रं तथा च पुनीतम् अस्ति, येन माध्यमेन अस्माकम् उत्तरप्रदेशे न केवलम् उत्तरप्रदेशे न अपितु देशे विश्वेऽस्मिन् संस्कृतस्य प्रचार प्रसारः भवति। एतदर्थम् उत्तरप्रदेश संस्कृत संस्थानं तथा च तत्र ये वरिष्ठाः सन्ति यथा सुधिष्ठ महोदयः ममापि ते गुरवः सन्ति, तो ते सर्वे धन्यवादार्हाः इति उक्त्वा अहं स्ववचोभिः यत् उक्तवान् अस्मि अवश्यमेव मम विश्वासः अत्र यत्र त्रुटयः भवन्ति या अभवन् तेषां कृते अहं क्षमां याचे। तथा च स्ववचनानि अत्रैव विरमामि। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। अस्तु, बहुशः धन्यवादाः भ्रात्रे। संस्कृतं जीवनं जीवितुं, संस्कृतं व्यवहर्तुं, संस्कृतं भाषयितुं, संस्कृतं पाठयितुं, प्रसारयितुं च अस्माकं कृते यद् अपेक्षितं तद्विषये अनेकैः उदाहरणैः स्व उद्बोधनेन अस्मान् अनुगृहीतवते, मार्गं च प्रशस्तीकृतवते। वक्तृमहोदयाय सादरं धन्यवादाः। भवतः प्रदत्तं पाथेयं स्वीकृत्य वयं सर्वे अग्रे चलिष्यामः। अधुना समागतेभ्यः धन्यवादान् व्यवहर्तुं तावत् अहम् अस्माकं सहयोगी योगेश महोदयं निवेदयामि। योगेश महोदय। अस्माकं सर्वेभ्यः ऑनलाइन प्रथम स्तरीय तथा च द्वितीय स्तरीय भाषा शिक्षण कक्षा ऑनलाइन मुखेन तत्र सञ्चालिताः वर्तन्ते। इमाः कक्षाः शुल्केन तत्र अस्माभिः तत्र अध्याप्यन्ते प्रशिक्षकैः। अद्य तत्र बौद्धिक सत्रम् अथवा प्रेरणा सत्रं वदामः, तत् सत्रम् अद्य आयोजितम्। अस्मिन् प्रेरणा सत्रे तत्र अस्माभिः यत् किमपि ज्ञातं, तो तत्र अद्य अस्माकम् अस्य कक्षायाः अस्य सञ्चालकाः अस्माकं निदेशकवर्याः श्रीमन्तः दिनेश महोदयाः, तेभ्यः धन्यवादं प्रकटयामः। तत्र अस्मभ्यम् एतादृशी व्यवस्था कल्पिता तैः। पुनश्च अस्य योजनायां प्रतिपदं पदं पदम् अस्माकं मार्गदर्शनं कुर्वन्ति अस्माकं प्रशिक्षणप्रमुखाः श्रीमन्तः सुधीष्ठ महोदयाः, तेभ्यः अपि वयं धन्यवादं प्रकटयामः। अस्माकं मार्गदर्शनं निरन्तरं कुर्वन्ति अस्माकं समन्वयक महोदयाः श्रीमन्तः धीरज महोदयाः, तेषाम् अपि धन्यवादं। पुनश्च समन्वयन गणे अस्माकं दिव्यरञ्जन महोदयाः, राधा महोदयाः वर्तन्ते, तत्र तेषां सर्वेषां वयं धन्यवादं ज्ञापयामः। पुनश्च तत्र अस्माकं संस्थाने ये केपि अधिकारिणः तत्र प्रशासनिक अधिकारिणः वर्तन्ते झा महोदयाः, तेषामपि धन्यवादं प्रकटयामः। पुनश्च अद्य आयोजिते सत्रे अस्माकं मार्गदर्शनं कृतवते श्रीमते अस्माकं ज्येष्ठाय सुधाकर महोदयाय हार्दं हृदयेन धन्यवादं ज्ञापयामः। यतोहि तस्य मार्गदर्शनेन अस्माभिः ज्ञातम् अस्माकं संस्कृतपठनेन को लाभः, तत्र संस्कृतम् अधीत्य वयं किं किं कर्तुं शक्नुमः, तत्सर्वं तस्य मार्गनिर्देशने अस्माभिः अद्य ज्ञातं। व्यस्ते सति अपि तेन स्वीयाः समयः निष्कासितः। वयं सर्वेपि तेन महोदयेन प्रेरिताः। बहु किमपि अस्माभिः तत्र अवगतं ज्ञातम् अपि। अतः अनुभव
तत्र वरिष्ठाय ज्येष्ठाय श्रेष्ठाय सुधाकर महोदयाय धन्यवादं प्रकटयामि। अत्र आयोजनं यैः प्रशिक्षकैः कृतं तेषां सर्वेषाम् अहं धन्यवादं प्रकटयामि। अस्माकं महेन्द्र महोदय, सविता महोदय, सत्यम महोदयः इत्येतेषां धन्यवादं करोमि। अत्र आयोजिते सत्रे यैः प्रशिक्षुभिः तत्र स्वीया तत्र प्रस्तुतिः प्रदत्ता तथा च स्वीयम् अनुभवम् इत्यादिकं कथितं तेभ्यः सर्वेभ्यः प्रशिक्षकेभ्यः धन्यवादं प्रकटयामि। अत्र संयुक्तो भूत्वा यैः अस्य सत्रस्य शोभा वर्धिता तत्र उपस्थितो भूत्वा अस्य सत्रस्य शोभायाः वर्धनं यैः जातं तेभ्यः सर्वेभ्यः अपि धन्यवादं प्रकटयामि। पुनश्च ये केपि अन्ये केपि आगताः न प्रशिक्षकाः केवलं तत्र सत्रे समवेतुः भूत्वा यैः स्वीयाः समयः प्रदत्तः तेभ्यः सर्वेभ्यः अन्येभ्यः अपि हार्दं धन्यवादं प्रकटयामि। अन्ते अत्र अस्माकं मार्गदर्शकाः ये केपि अत्र विद्यन्ते संस्थानस्य अधिकारिणः अन्ये केपि ये केपि रिक्ताः येषां नाम अहं न उक्तवान् तेभ्यः सर्वेभ्यः अपि अहं धन्यवादं करोमि। पुनश्च हार्दम् अभिनन्दनम् अपि करोमि। धन्यवादः। धन्यवादान् व्यवहृतवते योगेश महोदयाय अपि कोटिशः धन्यवादाः। सत्रमिदं भवतां समागतानां समुपस्थित्या पदाधिकारिणां संयोजनेन ज्येष्ठानां प्रशिक्षण प्रमुख समन्वयकानां च मार्गदर्शनेन शिक्षक बान्धवानां सहभागित्या सम्पन्नम्। तावत् शान्तिमन्त्राय अधुना अहं स्वयमेव उपस्थिता अस्मि। शान्तिमन्त्रं कुर्मः। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी सदने सदने जन जन वदने जयतु चिरं कल्याणी सत्यशील सौंदर्य समीरा ज्ञान जलागति सारा कल कल छल छल प्रवहतु दिशि दिशि पावन संस्कृत धारा। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति